गच्छन्ति पृष्ठानि पृष्ठानि हि दैवी सगुंसत् सगुंसज्जामि सगुंसदिति संसत् जामि वै वा एतत् कुर्वन्ति यत् यच्छ्रयः त्रयस्त्रिपुंसाः मञ्चः त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः अन्मञ्चो मध्ये निरुक्तः अनिरुक्तो भवति अनिरुक्त इत्यनिरुक्तः भवति तेनाजामि ऊर्ध्वानि पृष्ठानि भवन्त्यूर्ध्वाः ऊर्ध्वाश्छन्दोमाः छन्दोमा उभाभ्याम् छन्दोमा इति छन्दः माः उभाभ्यागो रूपाभ्यागो सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकं यन्त्यसत्रम् असत्रम् वै वा एतद्यत् यदछन्दोमम् अछन्दोमं यत् अछन्दोममित्यछन्दः मम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन सत्रम् देवता एव पृष्ठैरव अवरुन्धते पशून् छन्दोमैरोजः छन्दोमैरिति छन्दः मयैः ओजो वै वीर्यम् पृष्ठानि पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये पशुषु प्रतिष्ठन्ति त्रयस्त्रिपुंसाः अवस्थात् त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः अवस्थात् भवन्ति त्रयस्त्रिपुंसाः परस्तात् त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः परस्तान्मध्ये पृष्ठान्युरः उरो वै त्रयस्त्रिपुंसाः आत्मा त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः आत्मा पृष्ठान्यात्मने आत्मन एव तद्यजमानाः शर्म नह्यन्ते अनात्यै बृहद्रथन्तराभ्याम् यन्ति
रथन्तराभ्यामिति बृहत् रथन्तराभ्याम् यन्दीयम् इयम् वावरथन्तरम् रथन्तरमसौ रथन्तरमिति रथन्तरम् असौ बृहत् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव एव प्रतितिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्याञ्जसायनी अञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसा अयनी श्रुतिताभ्याम् श्रुति इति श्रुति ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् यन्ति यन्ति पराञ्चः पराञ्चो वै वा एते एते सुवर्गम् सुवर्गम् लोकम् स्वर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति ये अभ्यारोहन्तीत्यभि आरोहन्ति ये पराचीनानि पराचीनानि पृष्ठानि पृष्ठान्युपयन्ति उपयन्ति प्रत्यङ् उपयन्तीत्युपायन्ति प्रत्यङ् षडः षडहो भवति षडः इति षट् अहः भवति प्रत्यवरूढ्यै प्रत्यवरूढ्याधो प्रत्यवरूढ्या इति प्रति अवरूढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोर्लोकयोः लोकयोरुर्ध्वा ऊर्ध्वोत् उत्तिष्ठन्ति तिष्ठन्ति त्रिवृतः त्रिवृतोऽधि त्रिवृत इति त्रिवृतः अधित्रिवृतम् त्रिवृतमुप त्रिवृतमिति त्रिवृतम् उपयन्ति यन्ति स्तोमानाम् स्तोमानागो सम्पत्यै सम्पत्यै प्रभवाय सम्पत्या इति सम्पत्यै प्रभवाय ज्योतिः प्रभवायेति प्रभवाय ज्योतिरग्निष्टोमः अग्निष्टोमो भवति अग्निष्टोम इत्यग्निस्तोमः भवत्ययम् अयम् वावसः सक्षयः क्षयोऽस्मात् अस्मादेव एव तेन क्षयात् क्षयान्न नयन्ति यन्ति चतुर्विंशतिरात्रः चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धा मासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवहागः लोकः संवत्सरे
संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रतिष्ठन्ति तिष्ठन्त्यथो अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरेति चतुर्विंशति अक्षरा गायत्री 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 ब्रह्मवर्चसम् ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्मा वर्चसम् गायत्र्यैव एव ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मा वर्चसम् अवरुन्धते रुन्धतेति रात्रौ अतिरात्रावभितः अतिरात्रावित्यति रात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मा वर्चसस्य परिगृहीत्या इति परिगृहीत्यै अर्क्षा वै वा इयमलोमका अलोमकासीत् आसीत् सा कामयत अकामयतौषधीभिः ओषधीभिर्वनस्पतिभिः ओषधीभिरित्योषधीभिः वनस्पतिभिरिति वनस्पतिभिः प्रजायेय जायेयेति इति सा सैताः एतास्त्रिगोशतम् त्रिगोशतमो रात्रिः रात्रिरपश्यत् अपश्यत्ततः ततो वै वा इयमोषधीभिः ओषधीभिर्वनस्पतिभिः ओषधीभिरित्योषधीभिः वनस्पतिभिरिति वनस्पतिभिः प्राजायत अजायत ये प्रजाकामाः पशुकामाः प्रजाकामा इति प्रजाकामाः पशुकामा स्युः पशुकामा इति पशुकामाः स्युस्ते एता आसीरन् प्रैव एव जायन्ते प्रजया पशुभिः प्रजयेति प्रजया पशुभिरिति पशुभिः इयं वै वा अक्षुध्यत् सा सैता एताम् विराजमपश्यत् विराजमिति विराजम् अपश्यत्ताम् तामात्मन् अन्नाद्यमित्यन्नाद्यम् अरुन्धौषधीः वनस्पतीन् प्रजाम् पशून् प्रजामिति प्राजाम् पशून् तेन अवर्धत सा जेमानम् महिमानमगच्छद्ये य एवम् विद्वागुंस एता आसते
विराजम् विराजमेव विराजमिति विराजम् एवात्मन् आत्मन् धित्वा धित्वान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते वर्धन्ते वर्धन्ते प्रजया प्रजया पशुभिः प्रजयेति प्राजया पशुभिर्जेमानम् पशुभिरिति पशुभिः जेमानम् महिमानम् महिमानम् गच्छन्ति गच्छन्ति ज्योतिः ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र इत्यति रात्रः भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्यानुख्यात्यै अनुख्यात्यै पृष्ठः अनुख्यात्या इत्यनुख्यात्यै पृष्ठः षडः षडहो भवति षडः इति षट् अहः भवति षट् षड्वै वा अतवः अतवः षट् षट्पृष्ठानि पृष्ठानि पृष्ठैः पृष्ठैरेव एवर्तून् अतूनन्वारोहन्ति अन्वारोहन्त्युतुभिः अन्वारोहन्तीत्यनु आरोहन्ति अतुभिः संवत्सरम् अतुभिरित्युतुभिः संवत्सरन्ते संवत्सरमिति संवत्सरम् ते संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रतिष्ठन्ति तिष्ठन्ति त्रयस्त्रिगोषात् त्रयस्त्रिगोषात् त्रयस्त्रिगोषम् त्रयस्त्रिगोषादिति त्रयः त्रिगोषात् त्रयस्त्रिगोषमुप त्रयस्त्रिगोषमिति त्रयः त्रिगोषम् उपयन्ति यन्ति यज्ञस्य यज्ञस्य सन्तत्यै सन्तत्या अथो सन्तत्या इति सन्तत्यै अथो प्रजापतिः अथो इत्यथो प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै त्रयस्त्रिगोषः त्रयस्त्रिगोषः प्रजापतिम् त्रयस्त्रिगोष इति त्रयः त्रिगोषः प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव आरभन्ते रभन्ते प्रतिष्ठित्यै प्रतिष्ठित्यै त्रिणवः प्रतिष्ठित्या इति प्रतिष्ठित्यै त्रिणवो भवति त्रिणव इति त्रिनवः भवति विजित्या एकविगोषः विजित्या इति विजित्यै एकविगोषो भवति एकविगोष इत्येका विगोषः भवति प्रतिष्ठित्यै प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम् अथो इत्यथो रुचमेव एवात्मन् आत्मन् दधते दधते त्रिणवः त्रिणवो भवति त्रिणव इति त्रिणवः भवति विजित्या एकविगोषः विजित्या इति विजित्यै एकविगोषो भवति एकविगोष इत्येका विगोषः भवति प्रतिष्ठित्यै प्रतिष्ठित्यै अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम् अथो इत्यथो रुचमेव एवात्मन्
आत्मन् दधते चतुर्विगोषो भवति चतुर्विगोष इति चतुर्विगोषः भवति चतुर्विगोषतिः चतुर्विगोषतिरर्धमासाः चतुर्विगोषति चतुर्विगोषतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवहागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रतिष्ठन्ति तिष्ठन्त्यथो अथो एषः अथो इत्यथो एष वै विशुवान् विशुवन्तः विशुवन्तो भवन्ति विशुवन्त इति विशुवन्तः भवन्ति ये एवं विद्वागुंसः चतुर्विंशतिरात्रमासते प्रतिष्ठन्ति तिष्ठन्ति त्रयस्त्रिगुंशात् त्रयस्त्रिगुंशम् त्रयस्त्रिगुंशात् त्रयः त्रिगुंशात् त्रयस्त्रिगुंशमुप त्रयस्त्रिगुंशमिति त्रयः त्रिगुंशम् उपयन्ति यज्ञस्य सन्तत्यै अथो सन्तत्या इति सन्तत्यै अथो प्रजापतिः अथो इत्यथो प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै त्रयस्त्रिगुंशः त्रयस्त्रिगुंशः प्रजापतिम् त्रयस्त्रिगुंश इति त्रयः त्रिगुंशः प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव आरभन्ते प्रतिष्ठित्यै त्रिणवः प्रतिष्ठित्या इति प्रतिष्ठित्यै त्रिणवो भवति त्रिणव इति त्रिनवः भवति विजित्या एकविगुंशः विजित्या इति विजित्यै एकविगुंशो भवति एकविगुंश इत्येकविगुंशः भवति प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम् अथो इत्यथो रुचमेव आत्मन् दधते त्रिवृदग्निष्टुतु त्रिवृदिति त्रिवृदु अग्निष्टुद्भवति अग्निष्टुरित्यग्निस्तुत् भवति पाप्मानमेव तेन निर्दहन्ते दहन्तेऽथो अथो तेजः अथो इत्यथो तेजो वै त्रिवृत्तेजः त्रिवृदिति त्रिवृत् तेज एवात्मन् दधते पञ्चदश इन्द्रस्तोमः पञ्चदश इति पञ्चदशः इन्द्रस्तोमो भवति इन्द्रस्तोम इतीन्द्रस्तोमः भवतीन्द्रियम् इन्द्रियमेव रुन्धते सप्तदशः सप्तदशो भवति सप्तदश इति सप्तदशः अन्नाद्यस्यावरुध्ये अन्नाद्यस्येत्यन्नाद्यस्य अवरुद्ध्या अवरुद्ध्या इत्यवरुध्ये अथो इत्यथो प्रैव एव तेन जायन्त एकविगुंशो भवति एकविगुंश इत्येकविगुंशः भवति प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम्
अथो इत्यथो ऋचमेव एवात्मन् आत्मन् दधते दधते चतुर्विगोषः चतुर्विगोषो भवति चतुर्विगोष इति चतुर्विगोषः भवति चतुर्विगोषतिः चतुर्विगोषतिरर्धमासाः चतुर्विगोषतिरिति चतुर्विगोषतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवर्गः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवर्गे लोके प्रतितिष्ठन्ति तिष्ठन्त्यथो अथो एषः अथो इत्यथो एष वै विशुवान् विशुवान् विशुवन्तः विशुवानिति विशुवान् विशुवन्तो भवन्ति विशुवन्त इति विशुवन्तः भवन्ति ये य एवं विद्वागुंसः विद्वागुंस एताः एता आसते चतुर्विगुंशात् चतुर्विगुंशात् पृष्ठानि चतुर्विगुंशादिति चतुर्विगुंशात् पृष्ठान्युपयन्ति यन्ति संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रतिष्ठाय देवताः प्रतिष्ठायेति प्रतिष्ठाय देवता अभ्यारोहन्ति त्रयस्त्रिगोषात् आरोहन्ति त्रयस्त्रिगोषात् त्रयस्त्रिगोषम् त्रयस्त्रिगोषादिति त्रयः त्रिगोषात् त्रयस्त्रिगोषमिति त्रयः त्रिगोषम् उपयन्ति यन्ति त्रयस्त्रिगोषद्वै त्रयस्त्रिगोषदिति त्रयः त्रिगोषत् वै देवताः देवतास्वेव एव प्रतितिष्ठन्ति तिष्ठन्ति त्रिणवो भवति त्रिणव इति त्रिनवः भवति इमे वै लोकास्त्रिणवः त्रिणव एषु त्रिणव इति त्रिनवः एष्वेव एव लोकेषु प्रतितिष्ठन्ति द्वौ एकविगोषौ भवतः एकविगोषावित्येका विगोषौ भवतः प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम् अथो इत्यथो रुचमेव आत्मन् दधते बहवः षोडशिनो भवन्ति तस्मात् बहवः प्रजासु वृषाणः प्रजास्विति प्राजासु वृषाणो यदेते स्तोमाः यतिशक्ता भवन्ति यतिशक्ता इति अतिशक्ताः भवन्ति तस्मादियमोषधीभिः ओषधीभिर्वनस्पतिभिः ओषधीभिरित्योषधीभिः वनस्पतिभिर्व्यतिशक्ता वनस्पतिभिरिति वनस्पतिभिः यतिशक्ता व्यतिषज्यन्ते यतिशक्तेति अतिशक्ता व्यतिषज्यन्ते प्रजया व्यतिषज्यन्त इति अतिषज्यन्ते प्रजया पशुभिः प्रजयेति प्राजया पशुभिरिति पशुभिः य एवं विद्वागुंस एता आसते क्लुप्ताः अक्लुप्ता
वा एते एते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् यन्ति यन्त्युच्चावचान् उच्चावचानि हि स्तोमान् उपयन्ति उपयन्ति यत् उपयन्तीत्युपयन्ति यदेते एत ऊर्ध्वाः ऊर्ध्वाः क्लुप्ताः क्लुप्ताः स्तोमाः स्तोमा भवन्ति भवन्ति क्लुप्ताः क्लुप्ता एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् यन्ति यन्त्युभयोः उभयोरेभ्यः एभ्यो लोकयोः लोकयोः कल्पते कल्पते त्रिगोषदेताः एतास्त्रिगोषदक्षरा त्रिगोषदक्षरा विराट् त्रिगोषदक्षरेति त्रिगोषद अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते रात्रौ अतिरात्रावभितः अतिरात्रा विद्यति रात्रौ अभितो भवतः भवतोऽन्नाद्यस्य अन्नाद्यस्य परिगृहीत्यै अन्नाद्यस्येत्यन्नाद्यस्य परिगृहीत्या इति परिगृहीत्यै प्रजापतिः सुवर्गम् प्रजापतिरिति प्रजापतिः सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमैत् ऐत्तम् तन्देवाः देवा येन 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 छन्दसा येन येनेति येन येन छन्दसानु अनुप्रायुञ्जत अयुञ्जत तेन तेन नाप्नुवन् आप्नुवन्ते त एताः एतास्त्वात्रिगोशतम् द्वात्रिगोशतको रात्रेः रात्रेरपश्यन् अपश्यन् द्वात्रिगोशदक्षरा द्वात्रिगोशदक्षरानुष्टुक द्वात्रिगोशदक्षरेति द्वात्रिगोशतो अक्षराः अनुष्टुकानुष्टुभः अनुष्टुकित्यनोऽस्तुक आनुष्टुभः प्रजापतिः आनुष्टुभ इत्यानुष्टुभः प्रजापतिः स्वेन प्रजापतिरिति प्रजापतिः स्वेनैव एव छन्दसा छन्दसा प्रजापतिम् प्रजापतिमाप्त्वा प्रजापतिमिति प्रजापतिम् आप्त्वाभ्यारुह्य अभ्यारुह्य सुवर्गम् अभ्यारुह्येत्यभिआरुह्य सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनुये य एवम् विद्वागुंसः विद्वागुंस एताः एता आसते आसते द्वात्रिगुंशदक्षरानुष्टुक द्वात्रिगुंशदक्षरे द्वात्रिगुंशदु अक्षरा अनुष्टुकानुष्टुभः अनुष्टुकित्यनोऽस्तुक आनुष्टुभः प्रजापतिः आनुष्टुभ इत्यानुष्टुभः प्रजापतिः स्वेन प्रजापतिरिति प्रजापतिः स्वेनैव एव छन्दसा छन्दसा प्रजापतिम् प्रजापतिमाप्त्वा प्रजापतिमिति प्रजापतिम् आप्त्वा श्रियम् श्रियम् गच्छन्ति गच्छन्ति श्रीः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटेशाय
मङ्गलनिवासाय श्रीनिवासाय मङ्गलम्